नमस्ते गणपते त्वमेव प्रत्यक्षं त्वत्तमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवक्तं अवक्तारम् अवशोक्तारम् अवदातारम् अवदातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवतोर्ध्वात्तात् अवाढ्यात्तात् सर्वतोम पायी पायी समन्तात् त्वं वाङ्मयस्त्वं चिन्मय त्वम् आनन्दमस्त्वं ब्रह्ममय त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमय विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तो तिष्ठति सर्वं जगदिदं त्वयैलेष्मति सर्वं जगदिदं त्वयैपेत्यति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीत त्वमवस्थात्रयातीत त्वं देवत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्फुटोऽस्मिद्यं त्वं शक्तित्रयात्मकः त्वं योगिनो दायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूभुवस्वरं गणादिं पूर्णमूर्तय वर्णादन्तरनन्तनम् अनुस्वारोपत्तरः अर्धेन्दुलिखितं तारेण रुद्रम् एतत्त्वमनुस्वरूपम् अकारमध्यमरूपम् अनुस्वारस्यान्तरूपं बिन्दुरुत्तररूपं नादस्कन्धानं संगीतासन्धि सैषा गणेशविद्या गणकऋषि निश्चलुत गायत्री चण्डा गणपतिर्देवता ॐ गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुरस्रं पाशम् अंकुशधारिणं रथं च वर्धं हस्ते बिभ्राणं भूषगध्वजं लक्ष्टं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पशुभृतं भक्तानुकम्पितं जगत्कारणम् अच्युतम् आविर्भूतं च शुच्यतो प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति नित्यं स योगी योगिनां वरः नमो रातपते नमो गणपते नमः प्रतपते नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने श्रीसुते श्रीवर्धमूर्ते नमो नमः।